नमस्ते भिषग्गुर। नमस्ते, आगत्य उपविशतु। सुखी वा? आम्। अस्माकं कथानायकः न आगतो वा? न, सः कदापि बहिः न गच्छति। सर्वदा कक्षायामेव द्वारं बन्धयित्वा एकाकी उपविशति। भोजनमपि विरलतया स्वीकरोति। कथम् एतादृशं व्यतिचलनं? गतमासे सः उत्साही आसीत्। बहुदिनात् पूर्वमेव तस्य स्मितमुखं दृष्टं। भवान् तमेत्य भाषणं करोतु। कदाचित् मां प्रति किमपि वक्तुं न शक्यते। पाठम् अद्य एव आगच्छामि। अस्तु, धन्यवादः। पराजयः पराजयः सदा। तं मनुं पश्यतु। अस्माकं परिवारे भवत्सदृश नैकोऽपि वर्तते। टीवी मध्ये, मोबाइल मध्ये सदा टिक्टॉक द्वारा पठनं साध्यं वा? पाठनसमये पठनमेव करणीयः। वत्स, अस्मिन् लोके विजयिनां पराजितानां च अवकाशः तुल्य एव। पश्य, शास्त्रलोके अनेकानां पराजयानाम् अनन्तरमेव विजयमागच्छति खलु। अग्रे सरतु, विजयी भवतु। सञ्चारिणां विशालाः अनेकमार्गाः सन्ति किल। विघ्नः कदापि जीवनस्य अन्तः भवितुमर्हति। दुःखात्मकमियं चिन्ता निवारणीया। एकदा एकस्मिन् पराजयसमये सकलबान्धवाः मित्राण्यपि मां त्यक्तवन्तः। तत्समये गुरुवचनमेव मां प्रचोदितवान्। विशाले अस्मिन् लोके प्रगत्यर्थम् अनेकमार्गाः सन्ति। इतः परं कोऽपि पराजयो मे विघ्नः न भविष्यति।